श्रीगोविन्दाष्टकं सत्यं ज्ञानमनन्तं नित्यमनाकासं परमाकाशं गोष्ठप्राङ्गणरिङ्खणलोलमनायासं परमायासं मायाकल्पितनाकारमनाकारं भुवनाकारम् ष्मामानाथमनाथं प्रणमत गोविन्दं परमानन्दं वृस्नामत्सिहेति यशोदाताडनशैशवसन्त्रासं व्यादितवक्त्रालोकितलोकालोकचतुर्दश लोकालिं लोकत्रयपुरमूलस्तम्भम् लोकालोकमनालोकं लोकेशं परमेशं प्रणमत गोविन्दं परमानन्दं त्रैविष्टपरिपुवीरघ्नं क्षितिभारघ्नं भवरोगघ्नं कैवल्यं नवनीताहार मनोहारं भुवनाहारम् वैमल्यस्फुटचेतो मनाभासं शैवं केवलशान्तं प्रणमत गोविन्दं परमानन्दं गोपालं भूलीलविग्रहगोपालं कुलगोपालं गोपी खेलनगोवर्धनधृति लीलाविरलितगोपालं गोभिर्निगदित गोविन्दस्फुटनामानं बहुनामानं गोचरदूरं गो प्रणमत गोविन्दं परमानन्दं गोपीमण्डलगोष्ठीभेदं भेदावस्थमभेदाभम् शश्वद्गोखुरनिधूतोद्गत धूलीधूसरसौभाग्यं श्रद्धा भक्तिगृहीतानन्दमचिन्त्यं चिन्तितसद्भावं चिन्तामणिमहिमानं प्रणमत गोविन्दं परमानन्दम् स्नानव्याकुलयोषिध्वस्त्रमुपादायागमुपारूढं व्याधि संतरध दिग्ध्वस्त्रा ताः निर्धूतद्वयशोकविमोहं बुद्धं बुद्धेरं तस्थं सत् मात्र शरीरं तं प्रणमत गोविन्दं परमानन्दं कान्तं कारणकारणमादिमनादिं कालघनाभासं सुनृत्यं तं मुहुरत्यन्तं कालं कालकलातीतं कविताशेषं कलिदोषघ्नं कालत्रयगतिहेतुघ्नं प्रणमत गोविन्दं परमानन्दं बृन्दावनभुवि बृन्दारकगण बृन्दाराधितवन्द्यायां कुन्दाभामलमं सुमहानन्दम् वन्द्याशेषमहामुनिमानस वन्द्यानन्दपदद्वन्द्वं वन्द्याशेषगुणाब्धिं शेषगुणाब्धिम् प्रणमत गोविन्दम् परमानन्दम् गोविन्दाश्च गोविन्दार्पितचेतायः गोविन्दाच्युतमाधवविष्णो गोकुलनायककृष्णेति गोविन्दाघ्रिसरोजध्यानसुधा जलधौतसमस्ताघो गोविन्दं परमानन्दामृतमंन्तस्थं सतमभ्येति गोविन्दं परमानन्दामृतमं सतमभ्येति इति श्रीमद् शङ्कराचार्यविरचित श्रीगोविन्दाष्टकं सम्पूर्णम्